पातः विशेषकारेण हननम् उक्तमिति श्रीमदस्य तद् अन्य विचारात् प्रकृति अपि तद् अस्ति इति सा निन्दा। अनेन दृष्टान्तेन संवर्तका अपि स्वार्थेन विदुरिति उक्तम्। अतः स्वार्थं परिज्ञानात् धर्म सत्संगाभावात् साप उचित एवेति भाव अनेन देहार्थ प्रयत्नो न कर्तव्य इति च। तस्मात् अस्य वधो राजान सर्वार्थ वधो उच्यते इत्यादि वाक्ये रक्षया अवश्य विधाना च न ग्राह्यदेय केन सम्बन्धेन सम्बन्धी भवति इति विचार्यम्। तत्र आत्मनं भवति अल्प विवेके अपि तद्भेद दर्शनात् आत्मीयत्वं भवति स च आत्मीयत्वं किं निर्बन्धनेन इत्याह। ममेव एकस्मिन् शरीरेण आत्मीय बुद्धि शरीरस्य उत्पत्ति द्विविधा आद्य प्रत्ययं मलम् आमं मलम् जावमात्मं प्रत्ययं चेद्देहो न दातुमर्हति। अन्नमयत्वात् देहस्य आद्यस्येति च उक्तम्। पितृलोक पतित्वात् चेदुत्पत्ति मातृ भवति परलोक साधनात्वेन मातृ पितृ भवति पुत्रिका पुत्र प्रक्षेप तथैव शास्त्रार्थत्वात्। ऐसा स्वरूप स्थिति एव एक स्थिति एमथा केतु वा बलिन इति यावा आगकीर्तयो वा बध्यात घृणाति अत्यन्तं विचारश्चेत् अग्ने श्रुतोयति कृमि पक्षेन न ततः कस्यचित् तथा किमतः एवमिति एवं सर्वेषां साधनं देहम् आत्मसात् कृत्वा को वा जन्तुं हन्ति इति सम्बन्धः। तथापि विहान्यत्वयं देह साधनं वस्तुतस्तु अयं देहो न प्रोक्तानां मध्ये कस्यचिदपि भवितुमर्हति। अतः अव्यक्तमेव प्रभव उत्पत्ति स्थानम् अयनं स्थानं च न एतादृश घातकापि बहवो दृश्यन्ते इति चेत् तत्र असतात्र इति ये स शब्दवाद्याद्येव सन्तोऽपि तेनैव विधा इति अर्थः। तर्हि किं कर्तव्यमिति आकाङ्क्षामः असदिति असतो लक्षणं श्रीमदान्धस्येति श्रीमदेन अन्धस्य यथा भगवान् यस्य अनुग्रहम् इच्छामि हरिषेव तद्वनं सनरिति तथा नारद आह यथा काचकाम्रादीनाम् अन्धस्यं जनेन दत्ते दष्टि भवति न तु स्वभावतः एव अन्धस्यायं च श्रीमदेन अन्धस्य अभावो येनैव भवति तदेव अंजनं भवति तथा दारिद्र्यमेव दरिद्राणां च दूरदृष्टसहितं सम्पत्ति भाव सत्यत्यजनामपि व्याधादिनी परम दारिद्र्यं परमम् अंजनं न केवलं दारिद्र्यस्य दोषनिवर्तकत्वं किन्तु गुणजनकत्वम् इति आत्मोपयमेनेति आत्म उपमानं यत्र तज्ज्ञानम् आत्मैव पन्यं यत आत्मनि स्वदुःखानुभवः तथा सर्वस्यैव अनुसन्धानं यत आत्मसुखार्थे यतते दुःखनिवृत्त्यर्थं च ननु दुःखार्थं तथा सर्वेषामपि सुखदुःख नान्यस्येति अर्थे दृष्टान्तमाचेति दारिद्र्यं सर्वदुःखानि दानं दारिद्र्यं गतः सर्वाणि एव दुःखान्यनुभवति ननु दारिद्र्यप्रतिकार बाहुल्यात् स्वानुभावन एव कण्टकेन विद्वांग कण्टक आव्यतानां मन्यते एव वाञ्छन्ति जातापि दूरीकरोति लिङ्गै स्वानुभाव एव परदुःखज्ञापैः कुब्जा जीवसाम्यगत सर्वेषु जीवेषु समत्वं प्राप्तः न तथा अविद्वकण्टक समत्वं प्राप्नोति ननु तथापि दारिद्र्यस्य दुःखरूपत्वात् आद उत्तमत्वे अपि सर्वतो अनिष्टरूपत्वात् कथं तथा स्तूयत इत्याशङ्क्याः दरिद्रमिति दारिद्र्य मोक्षसाधकं स्वरूपतो दुःखरूपमपि तपोयत आसस्य मोक्षसाधकत्वं दरिद्र प्रथमतो निर्हान स्तंभ अहम लक्षणं तमो निर्गतो यस्मात् मोक्षे अहंकार भाव कारणम् अहमिति आत्मन्यं परत्वाद् व्यावृत्त्यर्थं स्तंभपदम् अहंकार स्तंभनेव ज्ञानग्रहम् असुचिरं भवति किंच सर्वम् अहमदेव मुक्तो भवति तद इच्छेव तत् कृत्यं क्लेशाधिक्यं प्राप्नोति तदा किमतः तद्हितस्य परं तपयति यद् कष्टेन वया कर्तव्यं तदा तस्य स्वभावतेव सम्पद्यते हितं तं च प्रयोजकम् किंच मोक्षे इंद्रियजय योग साहस सिद्ध स
साधनत्वेन यथा सांख्येन अहंकार भाव दारिद्र्य इंद्रियदेव स्वभावतेव भवति तदा नित्यमिति सर्वदा क्षुद्रामदेहस्य न आकांक्षिण इंद्रियाणां सुसुसन्त्यं विषया विनिवर्तते निराहारस्य देहिन इति वाक्यस्य दारिद्र्यस्य हेतु इंद्रिय प्रागल्भ्याभावात् देवहिंसा निवर्तते ज्ञान इंद्रिय प्रागल्भ्याभावाच्च तद्हेतु भूता तृष्णा विषयाभावच्च मनोरथ अरूपो तृष्णाम् अवशिष्यते तस्यापि निवृत्तिमः दारिद्र्यस्येति साधु संगात् तृष्णाम् अपगमः ते भगवत् प्रेरिता परिभ्रमन्ति लोकानाम् उद्धारार्थं तेन अनाद्रत दारिद्र्यस्यैव गृहे गच्छन्ति तेषां काण्डद्वयं निष्णातत्वम् साधने समदर्शिनैति तत्रापि विश्वासार्थं सदाचार्यो मुख्य तदा सर्वे क्षिणेति संतर्षमिति संतर्ष तृष्णा समीचे